श्रीमद् वाल्मीकि रामायणं सुंदरकांडं द्वादशः सर्गः चित्रगृह निकृञ्जादिन् नानास्थानेष्वन् अन्विष्या अप्राप्त सीता दर्शनो हनुमांश तस्या रावणेन प्रमापनादि संभाव्या कृत कार्यतया स्वयत्न वैफल्यं मन्वानः सुग्रीव दर्शनादिषु निर्विन्नोपि निर्वेदस्यानर्था पादकत्वं विचिन्त्यान् निर्वेदस्यैव फलोत्पादकत्वं निश्चिन्वन् पुनरन्वेष्टुमारभते अन्विष्टा किल प्रदेशो अपि अलब्ध सीता दर्शनः पुनश्च विषीदति सतस्य मध्ये भवतस्य संस्थितो लत गृहाश्चित्रगृहान् सतस्य मध्ये भवनस्य संस्थितो लता गृहान् चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनां सचिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य ताम् ध्रुवं न सीता ध्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली स राक्षसानां प्रवरेण बाला स्वशील संरक्षण तत्परा सती अनेन नूनं प्रति दुष्टकर्मणा हता भवेत् आर्यपथे परे स्थिता विरूपरूपा विकृता विवर्चसो महानना दीर्घ विरूप दर्शना समीक्षता राक्षस राजयोषितो भयाद् विनष्टो जनकेश्वरात्मजा सीताम् अदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरं नमेस्ति सुग्रीव समीपगा गतिः सुतीक्ष्णदण्डो बलवांश वानरः दृष्टमन्तःपुरं सर्वं दृष्टा राक्षस योषितः न सीता दृश्यते साध्वीवृता जातो मम श्रमः किं नु मां वानरः सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्वनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपासिष्ये कालस्य व्यतिवर्तने किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सह गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखं भूयस्तत्र विचेष्यामि न यत्र विचयः कृतः अनिर्वेदो हि सततं सर्वतेषु प्रवर्तकः करोति सफलं जनतोः जन्तोः कर्म यच्च करोति सः तस्माद् अनिर्वेदकरं यत्नं चेष्टे अहमुत्तमम् अदृष्टांश विचेष्यामि देशान् रावण पालितान् आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूय क्रीडागृहाणि च निष्कुटान्तररत्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूमि गृहाश्चैत्य गृहान् गृहाति गृहानपि उत्पतन् निपतंश्चापि निष्ठन् गच्छन् पुनः कचित् तिष्ठन् गच्छन् पुनः कचित् अपवृण्वन् च द्वाराणि कपाटान्यवघटयन् प्रविशन् निष्पतंश्चापि प्रपतन् उत्पतन्निव सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन्नन्यं कपिर्न जगामसः
प्राकारांतर वीत्यश्च वेदिकात् वेदिकाश्चैत्य संश्रयाः श्वभ्राश्च श्वभ्राश्च पुष्पक पुष्करिष् पुष्करिण्यश्च सर्वं तेनावलोकितं राक्षस्यो विविधाकार विरूपा विकृतास्तथा दृष्टा हनुमता तत्र नतुत्सा जनकात्मजा रूपेण प्रति प्रतिमा लोके परा विद्याधर स्त्रियः दृष्टा हनुमता तत्र नतु राघव नंदिनी नागम नागकन्या वरा रोगाः पूर्णचंद्र निबानना दृष्टा हनुमता तत्र नतु सास जनकात्मजाम् प्रपद्य राक्षसेन्द्रेण नागकन्या बलाधृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यंस्तां महाबाहू पश्यंशान्या वरस्त्रियः विषसाद महाबाहुर्हनुमान् मारुतात्मजः उद्योगं वानरेन्द्रेणां प्लवनं सारर् सागरस्य च व्यर्थं वीक्ष्यानिलसुतां चिन्तां पुनरुपागतः अवती विमानाश्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहत चेतनः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्वादशः सर्गः।